తొ టా టా ట్రి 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 श्रीशैलेशदया पात्रम् भीभक्त्यादिगुणार्णवम् यतीन्द्रप्रवणं वन्दे रम्यजामातरम् यस्तुतिं यतिपतिप्रसादिनीं व्याजहारयति राजविंशतिम् पन्नजनचातकाबुदम् नौमि सोऽन्यवर योगि पुङ्गवम् श्रीमाघवाघ्रिजलजद्वय नित्यसेवा प्रेमाविलाशय पराङ्कुशपादभ श्रीरङ्गराज चरणाम्बुजराजहंसम् श्रीमत्पराङ्कुशपदाम्बुजभृङ्गराजम् श्रीभट्टनाथ परकालमुखाब्जमित्रम् श्रीवत्सचिन्हचरणं यतिराजमीडे वाचायति सा वपुषा च युष्मत्पादारविन्दयुगलं भजता गुरुणा पुराधिनाथ कुरुकेशमुखाद्य पुंसाम् पादानुचिन्तनपर भवेयम् नित्यं यतीन्द्र तव दिल्यवपुस्मृतौ मे सक्तं मनो भवतु वाग्गुणकीर्तनेऽसौ कृत्यं च दास्य तु करद्वयस्य नृत्यन्तरेऽस्तु विमुखं करणत्रयं च अष्टाक्षराख्यमनुराजपदत्रयार्थनिष्ठाम् ममात्रविपराद्य यतीन्द्रनाथ शिष्टाग्रगह्यजनसेव्य भव पदाचे ऋष्टास्तु नित्यमनुभूय ममास्य बुद्धिः अल्पापि मे न भवदीयपदाब्जभक्तिः शब्दादि भोगरुचिरन् वहं ये धतेः नान्यत। नान्यत् तद्वारार्यतिराजधये श्रृन्दरव पुस्त्वहमीदृशोऽपि श्रुत्यादिसिद्धनिखिलात्मगुणाश्रयो वञ्चनपरोत्र यती रवर्ते दुःखावहोहमनिशम् तव दुष्टचेष्टः शब्दादिभोगनिरतः शरणागताख्यः त्वत्पादभक्त इव शिष्टजनौघमध्ये मिथ्याचरामि चरामि यतिराजत्ततोऽस्मि मूर्खः नित्यम् त्वहम् परिभवामि गुरुं च मन्त्रम् मूर्खः हन्त मनसा क्रियया च वाचा योऽहं चरामि सततं त्रिविधा पचारान् सोऽहं तवा प्रियकरः प्रियकृत्वदेवं कालं नयामि अतिराज ततोऽस्मि मूर्खः पापे कृते यदि भवन्ति भयानुतापलज्जाः पुनः करणमस्य कथं घटेत मोहेन मेन भवतीह भयादिलेशः तस्मात् पुनः पुनरघम् यतिराजकुर्वे अन्तर्बहिः सकलवस्तुषु सन्तमीशम् अन्धः पुरस्थितमिवाहमवेक्षमाणः कन्दर्पवस्य हृदयः भवामि हन्त पदग्रगमनस्य दुःखनिपातिनोऽपि देहस्थितौ मम रुचिस्तु न तन्निवृत्तौ एतस्य कारणमहो मम पापमेव नाथत्वमे तद्यतिराजशीघ्रम् वाचामगोचर महागुणदेशिकाग्र्य पुराभिनाथ कथिताखिलनै च पात्रम् एषोऽहमेव न पुनर्जगतीदृशस्तत् रामानुचार्य करुणैव तु मगतिस्ते शुद्धात्मया मुन ते शब्दादिभोगविषया रुचिरस्मदीया नष्टा भवत्रिह भवद्दययायतीन्द्र त्वासदासगणनाचरमावधौ यः तद्दासतैकरसदा विरता ममास्तु श्रुत्य ग्रवेद्य निज दिव्यगुणस्वरूपः प्रत्यक्षता उपगतस्त्रि हरङ्गराजः वश्यः सदा भवति ते राज तस्मात् स्वकीयजनपापविमोचने त्वम् कालत्रयेपि निर्मिताति पापक्रियस्य शरणं भगवत्क्षमैव सा च त्वयैव कमलारमणेर्थिता यत् क्षेमस्येव हियतीन्द्र भवच्छ्रिताना श्रीमन् यतीन्द्रतवदुर्यपदाब्जसेवा श्रीशैलनाथ श्री करुणा परिणाम दत्ता कामन्वहं मम विमर्धयनाथ तस्याः कामं विरुद्धमखिलं च निवर्तय त्वम् यदि न मद्यतु मामकीनम् अङ्गीकुरुष्व यतिराजदयाभुराशे ज्ञोऽयमात्मगुणलेश विवर्जितश्च तस्मादनन्यशरणो भवति अनन्यशरणो भवतीति मत्वा इति यतिकुलधुर्यमेधमानैः श्रुतिमधुर दर्शयन्तम् वरवरमुनिमेव चिन्त न चेत्रा मानुजेत्येष चतुरा चतुरक्षरी कामवस्थां प्रपद्यन्ते जन्तवो हन्तमादृशः पुण्यां भोजविकासाय पापध्वान्तक्षयाय च श्री रामानुज दिवाकरः तृणीकृत विरुञ्चादिनिरङ्कुशविभूतयः रामानुज पद भोज समाश्रयणशालिनः